यत् स्वामिना शिक्षणविषये उक्तमस्ति, तत्र स्वामिनः वदन्ति विवेकानन्दाः यत् आङ्ग्लभाषया मया पठितं तद्वाक्यं यत् टु मी द वेरी एसेन्स् आफ् एजुकेशन् इस् कान्सन्ट्रेशन् आफ् मैण्ड् एण्ड् नाट् जस्ट् कलेक्शन् आफ् फैक्ट्स् एण्ड् इफ् ऐ हेव् टु डू मै एजुकेशन् ओवर् अगेन् ऐ विल् फस्ट् डेवलप् द पावर् आफ् कान्सन्ट्रेशन् एण्ड् डिटाच्मेण्ट् एण्ड् देन् वित् दीस् पर्फेक्ट् टूल्स् ऐ विल् पिक् अप् द फैक्ट्स् एट् विल्. एतस्य अर्थः कः? तत्र स्वामिनः वदन्ति यत् सर्वस्य शिक्षणस्य सारभूतम् अस्ति चित्तस्य एकाग्रता. अग्रे वदति स्वामिनः यत् यदि स्वामिना पुनरपि नाम सर्वं शिक्षणं स्वीकरणीयम् अस्ति तर्हि अहं प्रथमं चित्तैकाग्रता तथा च डिटाच्मेण्ट् इत्यस्य अर्थः सम्यक्तया संस्कृतेन न वक्तुं शक्नोमि अहं, परम् अहं चिन्तयामि यत् केवलं साक्षी भूत्वा सर्वान् प्रति नाम किं द्रष्टव्यम्, साक्षीभूतभावेन सर्वं द्रष्टव्यम् इति स्यात्. अस्तु, तर्हि अत्रापि कान्सन्ट्रेशन् आफ् मैण्ड् नाम एकाग्रता आवश्यकी. अहं चिन्तयामि न एतत् तत्त्वं तु प्रत्येकं कार्यस्य विषये अपि युक्तं योग्यं, नाम तत् तत्र आवश्यकमपि. यदि चित्तैकाग्रता अस्ति तर्हि फलविषये चिन्ता न करणीया. फलविषयकी चिन्ता अकृत्वा यदि कोऽपि जनः कार्यं करोति तर्हि फलं नाम उत्तमं फलं पूर्णं फलं प्रत्यागच्छति एव, सः प्राप्स्यति एव. परं यदि एकाग्रचित्ततया न करोति तर्हि फलम् अपि यथा मया पूर्वोक्तं बाधित एव भवेत्, फलं न प्राप्स्येत अपि इत्यपि शक्यम्. इति एकः अर्थः मम मनसि आगतः. तर्हि यदि वयं यथा वयम् अधिकाधिकं चिन्तनं कुर्मः तर्हि वयं नाम ज्ञास्यामः यत् अत्र कीदृशः गभीरः अर्थः अस्ति. तर्हि किं करणीयम्? अहं चिन्तयामि यत् श्रद्धालुतया श्रद्धाभावेन अथवा श्रद्धया अस्य पठनम् अनुकरणं करणीयं, चिन्तनं करणीयम् इति अहं चिन्तयामि. परम् अत्र किं करणीयम्? गीतासु गीता कर्तव्या. एतत् केवलं पठनार्थं नास्ति, एतत् सर्वम् अनुभवयोग्यं ज्ञानम् अस्ति इति मनसि निधाय, इति श्रद्धा मनसि संस्थाप्य यदि वयं तस्य पठनं कुर्मः जीवने यत्र कुत्रापि समयः आगच्छति नाम प्राप्ते समये एतेषां तत्त्वानां तद्गतानां तत्त्वानां स्मरणं कृत्वा श्रद्धया यदि वयं कर्म कुर्मः तर्हि अपेक्षितं फलम् अवश्यमेव नाम प्राप्नुमः एव इति अहं चिन्तयामि. अत्र एकं वाक्यं पुनरेकवारं स्मर्यते, नाम मम एकेन मित्रेण प्रवासे नाम श्रुतं कस्माच्चित् मुखात् यत् यदा भवन्तः स्वमतानुसारम् अथवा स्वइच्छानुसारं कर्म कुर्वन्ति तदा भगवतः इच्छानुसारं फलं प्राप्नुवन्ति. परं यदा कर्म भगवदिच्छानुसारं कुर्वन्ति तदा फलं
स्वेच्छानुसारं न प्राप्नुवन्ति इति. इत्यतः अहं चिन्तयामि यत् मूलतः श्रद्धा तु आवश्यकी एव, तर्हि एव तस्य ज्ञानं भवति, तदनुगुणम् आचरणमपि आवश्यकं, तदनन्तरं तदनुगुणं फलं नाम प्राप्यते एव.